श्री गुरुभ्यो नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। नमः सर्वेभ्यः। कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयस्य स्कूल ऑफ शास्त्रिक लर्निंग इत्याख्येन शास्त्रविद्या गुरुकुलेन प्रचाल्यमानायां शास्त्रदीपिकाख्यायां शास्त्रव्याख्यानमालायां सर्वेषां स्वागतम्। इयञ्च व्याख्यानमाला अस्माकं कुलगुरूणाम् आचार्य पेन्ना मधुसूदन आचार्याणां मार्गदर्शनेन एवमेव स्कूल ऑफ शास्त्रिक लर्निंग इत्यस्य संचालकानाम् आचार्य पराग जोशी महाभागानां च मार्गनिर्देशने प्रचलति। अद्य अस्यां व्याख्यानमालायां पंचम व्याख्याने राहुल कुमार झा महाभागाः अत्र उपस्थिताः सन्ति। एते अस्माकमेव विश्वविद्यालयस्य वेदविभागे सहायक प्राध्यापकरूपेण कार्यरताः सन्ति। आचार्याः भवद्भ्यः स्वागतम्। अद्य इमे आचार्याः निरुक्ते निपातः इत्यस्मिन् विषये तत्र व्याख्यानं करिष्यन्ति। आचार्य भवद्भिः कर्तुं अस्तु अस्तु आम् धन्यवादः। ओम वागीशाद्यः सुमनसः सर्वार्थानामुपक्रमे यं नत्वा कृतकृत्या स्युः तं नमामि गजाननं। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सर्वेभ्यो नमो नमः। उपस्थितानां सर्वेषां प्रणति पुरस्सरम् अद्य मम विषयः निरुक्ते निपातः। साक्षात् अहं विषयं प्रति गच्छामि। निरुक्ते निपातः वयं सर्वे जानीमः यत् निरुक्तं षड् वेदाङ्गेषु अन्यतममस्ति। निरुक्तं निघण्टोः महत्वपूर्णा टीका अस्ति इति वयं जानीमः। निरुच्यते निःशेषेण उपदिश्यते तत् पदार्थ बोधनाय पदजातं यत् तत् निरुक्तम् इति। निरुक्तस्य रचयिता आचार्य यास्कः इति प्रख्यातः वर्तते। इदानीं यत् निरुक्तम् अस्ति निघण्टोः व्याख्याग्रन्थः निरुक्तः। निघण्टोः व्याख्याग्रन्थः महाभारतस्य शान्ति पर्वनुसारं निघण्टोः रचयिता प्रजापति हिरण्यगर्भ प्रजापति वर्तते। परन्तु इतिहासकारैः लिखति, इतिहासकार द्वारा एवं शास्त्रेषु निगदितमस्ति यत् इतिहासकाराः लिखन्ति यत् निघण्टोः रचयिता आचार्य यास्कः एव। आचार्य यास्कः निरुक्तस्य प्रथमाध्यायस्य द्वितीये पादे निपातवर्णनं करोति। अद्यतनीय मम विषयः अयमेव वर्तते। वेदार्थे निरुक्तस्य कुत्र कथम् उपयोगः भवति उदाहरणेन सह इदानीं मया उच्यते। प्रथमं यास्कः प्रथमे पादे लिखति तद् एतानि चत्वारि पदजातानि पदानां चतुर्धा विभाजनं कृतं वर्तते निरुक्ते। प्रथमः भवति नाम, आख्यात, उपसर्ग, निपातः इति। नाम तत्र भावप्रधानम् आख्यातं तत्र नाम आख्यातस्य लक्षणं भावप्रधानम् आख्यातं नाम्नः लक्षणं यथा सत्त्वप्रधानानि नामानि। उपसर्ग तथा निपात। इदानीं मम विषयः निपातः। तत्र निपातस्य लक्षणं लिखन् यास्कः लिखति उच्चावचेषु अर्थेषु निपतन्ति इति निपाताः। इदानीं उच्चावचेषु अर्थात् अनेक प्रकारेषु, उच्चावचेषु अर्थात् अनेक प्रकारेषु अर्थेषु निपतन्ति पतन्ति इति निपाताः।
बहुषु अर्थेषु निपातस्य प्रयोगः भवति। अनेक अर्थेषु इदानीम् अस्य विभागः क्रियते चेत् निपातस्य त्रयः भेदाः सन्ति। त्रयः भेदाः। प्रथमः उपमार्थकनिपातः, द्वितीयः कर्मोपसंहार्थकनिपातः, तृतीयः पदपूर्त्यर्थकनिपातः इति त्रिविधा व्यवस्था अत्र कृता वर्तते यास्केन। इदानीं क्रमशः वयं पश्यामः चेत् यास्कः उदाहरणेन सह पश्यामः। ततः पूर्वं उपमार्थकनिपातः निपातम् अव्ययम् इति व्याकरणसूत्रमस्ति। अव्ययं यद् भवति सः तदेव अव्ययम् अत्र निपातरूपेण प्रकल्पितमस्ति। अहं नाम वदामि। यथा उपमार्थकनिपातः, वेदार्थे कथम अस्य प्रयोगः भवति इति इदानीं पश्यामः। प्रथमः उपमार्थकनिपातः चत्वारः भवन्ति। इव, न, चित्, नु। द्वितीयः निपातः भवति कर्मोपसंग्रहार्थकनिपातः। अस्य अपरं नाम भवति अर्थोपसंग्रहार्थकनिपातः। पश्यामः अस्मिन् गणे के निपाताः आगच्छन्ति। यथा च, वा, आ, अह, ह, किल, हि, ननु, खलु, शश्वत्, नूनम्। एते कर्मोपसंग्रहार्थकनिपाते आगच्छन्ति। इदानीं पदपूर्त्यर्थकनिपातः। पदपूर्त्यर्थकनिपातस्य अपरं नाम भवति अनर्थकनिपातः। वेदे अस्य अर्थः न भवति, केवलं पदपूर्त्यर्थे एव एतेषां प्रयोगः भवति। यथा कम्, इम्, इत्, उ, त्व, त्वत्। एते निपाताः पदपूर्त्यर्थकनिपाताः कथ्यन्ते। इदानीं क्रमशः पश्यामः। यथा निपातविषये वयं चर्चयामः चेत् तत्र तेषाम् एते चत्वारः उपमार्थकनिपाताः भवन्ति। चत्वारः उपमार्थकनिपाताः। प्रथमः भवति इव। इव इति निपातः लोकेपि भवति, वेदेपि भवति। लोके उपमार्थकः भवति, वेदेपि उपमार्थकः भवति। उदाहरणेन पश्यामः। तत्र इव इति भाषायाम् यथा भाषायाम् अर्थात् लौकिकसंस्कृते भाषायाम् इव इत्यस्य प्रयोगः उपमार्थे भवति। पुनः अन्वाध्यायम् यथा वेदेपि अस्य प्रयोगः उपमार्थे एव भवति। यथा अग्नि इव, इंद्र इव। ऋग्वेदस्य 10मे मण्डले अस्य प्रयोगः दृश्यते। अग्नि इव, इंद्र इव इति उपमार्थकप्रयोगः। अग्रे गच्छामः। न निपातः। अयं निपातः उपमार्थे भवति, परन्तु वेदे उपमार्थे। अत्र वेदस्य चर्चा मया क्रियते, परन्तु अत्र शङ्का भवति। नकारः निषेधार्थी भवति लोके। लौकिकसंस्कृते सर्वत्र नकारः निषेधार्थी भवति। निषेधार्थरूपेण प्रयोगः शास्त्रेषु दृश्यते, परन्तु वेदे किं भवति? निषेधार्थे अपि भवति, उपमार्थे अपि भवति। अतः यास्कः लिखति नेति प्रतिषेधार्थियो भाषायां लौकिकसंस्कृते भाषायां नकारस्य प्रयोगः निषेधार्थे भवति। इदानीं प्रतिषेधार्थे भवति इति निषेधार्थे भवति। प्रतिषेधार्थीयः इति शब्दः प्रतिषेधः अर्थः प्रयोजनं यस्य सः प्रतिषेधार्थः। प्रतिषेधार्थ एव प्रतिषेधार्थीयः इति अत्र प्रयोगः। प्रतिषेधार्थीयः विचिकित्सार्थीयः इति समानपदम्, समानार्थपदम्। इदानीं पश्यामः। इदानीम् अस्माकं तत्र शङ्का भवति। का शङ्का? नकारस्य प्रयोगः कुत्र वयं चिन्तयामः? वेदे नकारस्य कुत्र प्रयोगः उपमार्थे भवति?
कुत्र प्रतिषेधार्थे भवति। इदानीं स्पष्टयामः चेत् नकारः सर्वत्र आगच्छति प्रायः वेदे, परन्तु कुत्र अस्य प्रयोगः उपमार्थे भवति, कुत्र वयं कथं ज्ञातुं शक्नुमः अत्र उपमार्थीयः निपातः नकारः, अत्र उपमार्थीयः निपातः प्रतिषेधार्थीयः निपातः चेत् यास्कः लिखति पुरस्तात् उपचारस्य तस्य यत् प्रतिषेधति पुरस्तात्। इदानीम् उदाहरणेन पश्यामः, उदाहरणद्वारा वयं पश्यामः यथा नेन्द्रं देवम् अमंसत, अत्र प्रतिषेधार्थः नेन्द्र न इन्द्रं देवम् अमंसत इति अत्र प्रतिषेधार्थीयः निपातः। कथं चेत् कथयति यत् प्रतिषेधति तस्य पुरस्तात् उपचारः, अर्थात यस्य प्रतिषेधः क्रियते तस्य पुरस्तात् नकारस्य प्रयोगः वेदे भवति निषेधार्थे। यस्य प्रतिषेधः, अत्र इन्द्रस्य प्रतिषेधः क्रियते, अतः नकारस्य प्रयोगः पूर्वम् एव कृतं वर्तते। उपमार्थीयः कृतं भवति, प्रतिषेधार्थे यस्य प्रतिषेधः क्रियते तस्य प्राक् नकारस्य प्रयोगः वेदे दृश्यते। अतः वयं चिन्तयामः अत्र नकारः प्रतिषेधार्थीयः, प्रतिषेधार्थे प्रयोगः। इदानीम् उपमार्थीयः कथं भवति चेत् कथयति उपरिष्टात् उपचारस्य यत् येन उपमिमीते। उदाहरणद्वारा पश्यामः यथा दुर्मदासो नसुरायाम्। इदानीं पश्यतु, दुर्मदासो नसुरायाम् इति उपमार्थीयः, उपमार्थे अत्र नकारस्य प्रयोगः। दुर्मदासो न सुरायाम् कथं भवति, उपरिष्टात् उपचारस्य येन उपमिमीते, अर्थात येन उपमिमीते तस्य उपरिष्टात् अनन्तरं प्रयोगः क्रियते। यथा दुर्मदासः अस्य उपमा दीयते, अत्र उपमा भवति। दुर्मदासः इत्यस्य शब्द यस्य उपमा इदानीं दीयते तस्य अनन्तरं नकारस्य प्रयोगः उपमार्थीयः भवति वेदे। प्रतिषेधार्थे पूर्वं भवति, निषेधार्थः अनन्तरं भवति। अत्रैव भेदः। यत्र कुत्रापि यस्य निषेधः क्रियते तस्य प्राक् पूर्वं नकारस्य प्रयोगः निषेधार्थीयः, तथा अनन्तरं यः नकारः भवति सः नकारः उपमार्थे प्रयोगः। इदानीं इव न चित्, चित् निपातः, चित् निपातः, चित् निपातस्य प्रयोगः कथं भवति, चित् निपातस्य प्रयोगः चित् इति एषा अनेक कर्म इति लिखितमस्ति, अनेक कर्म। इदानीं पश्यतु, कर्म शब्दस्य अर्थः अर्थ भवति इति निरुक्तकारः स्वयमेव स्पष्टयति। कर्म शब्दस्य अर्थः कर्म अर्थ एव भवति सर्वत्र निरुक्ते इति वयं ध्यानम् अत्र भवतु सर्वेषां। चित् निपातस्य विषय इदानीं वदामः। चित् निपातः बहुषु अर्थेषु प्रयोगः भवति। उपमार्थे तु भवति एव, परन्तु अन्येषु अपि अर्थेषु प्रयोगः भवति। पूजार्थे अपि चित् इत्यस्य निपातस्य प्रयोगः भवति। पूजार्थे कथं, यथा प्रश्नः यास्कः स्वयमेव प्रश्नं करोति, तदा तस्य उत्तरं स्वयमेव ददाति। यथा आचार्यश्चित् इदं ब्रूयात्, अत्र आचार्यश्चित् इदं ब्रूयात्, आचार्यः एव अस्य प्रश्नस्य उत्तरं दातुं समर्थः। अत्र पूजार्थः, पूजार्थे चित् इत्यस्य प्रयोगः। पुनः प्रश्नः भवति आचार्यः कस्मात्, किमर्थम् आचार्यः चेत् लिखति यास्कः आचिनोत्यर्थान्, आचिनोति बुद्धिमति वा आचारं ग्राहयति, आचारं ग्राहयति आचिनोत्यर्थान् आचिनोति बुद्धिमिति वा। अस्मिन् विषये मया न गम्यते तत्र। इदानीं चित् निपातः अत्र पूजार्थे प्रयोगः। उपमार्थे प्रयोगस्य उदाहरणम् अस्ति दधिचित् इति उपमार्थे।
अत्र निन्दार्थे अपि चित् इत्यस्य निपातस्य प्रयोगः भवति। यथा कुल्माषांश्चिद् आहर, कुलेषु सीदन्ति इति कुल्माषाः। अतः यथा कुल्माषांश्चिद् आहर, अन्यत् किमपि नास्ति चेत् कुल्माषमेव आनय इति अत्र निन्दार्थः। अन्यत् किमपि नास्ति चेत् तदेव आनय इति निन्दार्थे अत्र चित् इत्यस्य प्रयोगः भवति। इदानीम् अन्तिमः उपमार्थकनिपातस्य अन्तिमः निपातः भवति नु। नु इदानीं नु इति एषः अनेककर्म। नु अपि अनेकार्थे प्रयोगः भवति। नु इत्यस्यापि अनेकार्थे प्रयोगः अत्र कल्पितः वर्तते वेदे। कथं? हेत्वपदेशे अपि भवति, अनुपृष्ठे अपि भवति, उपमार्थे अपि भवति। उपमार्थे तु भवति एव, परन्तु विशेषतया अनुपृष्ठे हेत्वपदेशे अत्र नु इत्यस्य प्रयोगः दृश्यते वेदेषु। कथम्? उदाहरणं पश्यामः। ऋग्वेदस्य एकस्मिन् मन्त्रे वृक्षस्य नूते पुरोहितवयाः वयाः, वृक्षस्य ते पुरोहितशाखाः। अत्र वृक्षस्य नूते पुरोहितवयाः, अत्र नकारः उपमार्थे प्रयोगः। अनुपृष्ठे अपि यदा इदं नु करिष्यति इति अनुपृष्ठे, हेत्वपदेशे अनुपृष्ठे हेत्वपदेशे इदं नु करिष्यति इति हेत्वपदेशे, कथं नु करिष्यति इति अनुपृष्ठे, अनुपृष्टार्थे। वृक्षस्य नूते पुरोहितवयाः अत्र उपमार्थे। इदानीं मन्त्रेऽस्मिन् आगच्छति वृक्षस्य ते पुरोहितवयाः शाखाः। शाखा शब्दस्य विषये अत्र निपातस्य चर्चा भवति, अतः शब्दार्थविषये अपि चिन्तयामः। शाखा शब्दस्य निर्वचनं कथं करोति यास्कः? वयं जानीमः खम् आकाशम्। इदानीं शाखाविषये यथा अत्र निर्वचनसिद्धान्तः वयं जानीमः। यास्कस्य निरुक्तं यदस्ति तत् किमस्ति? पञ्चविधं निरुक्तं भवति। वर्णागमो वर्णविपर्ययश्च द्वौ चापरौ वर्णविकारणासौ धातोस्तदर्थातिशयेन योगात् तदुच्यते पञ्चविधं निरुक्तमिति। तद्वत् हिंस शब्दस्य रूपं कथं भवति इति यास्कः कथयति वर्णविपर्ययं कृत्वा। तद्वत् अत्र शाखा शब्दः, शाखा शब्दस्य विषये चर्चयामः चेत् कथयति शाखा खम् आकाशं, खशयाः भवन्ति। शाखा खशयाः भवन्ति। ख आकाश, खम् आकाशं, आकाशे शेरते इति खशयाः। शाखा सदा सर्वदा आकाशे शयनं करोति, अतः तस्य नाम शाखा। खशया भवन्ति। ख आकाशे शेरते इति शाखा, खशया भवन्ति इति यास्कस्य निर्वचनम्। इदानीं उपमार्थकनिपातस्य विषये वयं दृष्टवन्तः। इदानीं कर्मोपसंग्रहार्थकनिपातः अथवा अर्थोपसंग्रहार्थकनिपातः। इदानीं लक्षणं पश्यामः चेत् कथयति यस्य आगमात् अर्थपृथक्त्वम् अहविज्ञायते न तु औदेशिकमिव विग्रहेण पृथक्त्वात् स कर्मोपसंग्रहनिपातः। यथा रामलक्ष्मणौ दत्तं तेन। यस्य आगमात् अर्थपृथक्त्वम् अहविज्ञायते न तु औदेशिकम् एव विग्रहेण तद् अर्थोपसंग्रहनिपातः अस्माकं शास्त्रे निर्दिष्टम् अस्ति। अत्र अर्थोपसंग्रहनिपातः कथं भवति, तथा के अर्थोपसंग्रहनिपाते आगच्छन्ति, के आगच्छन्ति इति विषये इदानीं चर्चयामः। अत्र मया पूर्वमेव उक्तं च, आ इत्यादि बहवः सन्ति। क्रमेण पश्यामः, स्वल्पस्य कालातः शीघ्रं पश्यामः। उदाहरणेन यथा च, अत्र चकारनिपातः समुच्चयार्थे प्रयोगः। यथा
उदाहरणं पश्यामः चेत् अहं च त्वं च वृत्रहन् इति मन्त्रांशः। अहं च त्वं च अहं हे वृत्रहन् इन्द्र, अहं च त्वं च संयुज्याव इति शेषः। अर्थात् अस्य अर्थः अत्र समुच्चय अर्थे चकारस्य प्रयोगः दृश्यते। इदानीं समुच्चयार्थे एव आ इत्यस्य प्रयोगः, यथा ये देवेभ्यश्च पितृभ्यः आ इति। अत्र आकारः एतस्मिन्नेव अर्थे समुच्चयार्थे एव आ इत्यस्य प्रयोगः वर्तते। यत्र कुत्रापि वेदे आ उपसर्ग आ निपात आगच्छति चेत् एवं वक्तुं शक्नुमः अत्र समुच्चयार्थे आ इत्यस्य प्रयोगः। इदानीं वा वा निपातः अर्थद्वये प्रयुक्तः, विचारणार्थे समुच्चयार्थेपि। विचारणार्थे समुच्चयार्थे अर्थद्वय अत्र प्रयुक्तः। विचारणार्थे कथं भवति चेत् कथयति हन्ताहं पृथिवीम् इमां निददानीह वेहवा इति। वा अत्र कुत्र स्थापयामि, इयं पृथिवी कुत्र स्थापयामि इति अत्र विचारणार्थः। इदानीम् एवम् अहम् इमां पृथिवीम् इह लोके अथवा दक्षिणस्कन्धे इह वा सभ्येति ददानि अवस्थापयामि इति अत्र विचारणार्थः निपातः वा। विचारणार्थे अत्र निपातस्य प्रयोगः वा इत्यस्य प्रयोगः। पुनः समुच्चयार्थे कथं भवति, वायुर्वात्वा मनुर्वात्वा इति अत्र समुच्चयार्थः। वा अत्र मंत्रे समुच्चयार्थे प्रयोगः। यथा वायुर्वात्वा मनुर्वात्वा गन्धर्वाः 27 हे अश्व, अस्य कथं भवति, हे अश्व वायुश्च त्वां मनुश्च त्वां गन्धर्वा एते 27 युञ्जन्ति त्वाम् अस्मिन् रथे। अत्र समुच्चयार्थे वा इत्यस्य प्रयोगः। इदानीम् अह तथा ह, अह इति च ह इति च विनिग्रहार्थियो पूर्वेण सम्प्रयुज्येते। विनिग्रहार्थी अर्थे अह ह इत्यस्य प्रयोगः। यत्र इदानीम् उदाहरणं पश्यामः, यथा अयम् अह इदं करोतु, अयम् अह इदं करोतु इदम्, अर्थात् अयम् अह इदं करोति। ह इत्यस्य प्रयोगः इदं ह करिष्यति इति। अत्र हकारस्य अह तथा ह इत्यस्य प्रयोगः विनिग्रहार्थी अर्थे वर्तते। विनिग्रहार्थीयः अर्थात् पृथक् भावः एवं ज्ञानं भवेत्। विनिग्रहार्थी अर्थात् पृथक् भावः इति। इदानीं उ इत्यस्य प्रयोगः, वयं संस्कृतज्ञाः स्मः, संस्कृतं जानीमः, तथा उकारस्य प्रयोगः अत्र विनिग्रहार्थी अपि भवति, पदपूर्त्यर्थे अपि भवति। इदानीं पश्यतु, उदाहरणेन पश्यामः, विनिग्रहार्थी अर्थे कथं भवति चेत् मृषे मे वदन्ति सत्यमूते वदन्ति। मृषे मे वृषलाः वदन्ति, वृषलाः मिथ्यावादिनः सन्ति इति। अत्र सत्यमूते ब्राह्मणाः वदन्ति इति। सत्यमु उकारः अत्र विनिग्रहार्थी अर्थे पृथक् करणार्थे प्रयोगः कृतः वर्तते। ब्राह्मणाः सत्यवक्तारः सन्ति, वृषलाः असत्यवक्तारः सन्ति इति अत्र स्पष्टम्। इदानीं पदपूर्ति अर्थे अपि वेदे उकारस्य प्रयोगः भवति। यथा इदमु तदु, तद् शब्दः इदं शब्दः, परन्तु पदपूर्त्यर्थे इदमु तदु ऋग्वेदस्य 4थे मण्डले तथा प्रथमे मण्डले अपि अस्य प्रयोगः दृश्यते, अस्य मन्त्रः अस्माभिः दृश्यते। अग्रे पश्यामः, हि इति एषः अनेककर्म, अनेकार्थे कर्म शब्दस्य अर्थः भवति। अतः हि इत्यस्य अनेकार्थे प्रयोगः अत्र वर्तते। यथा हेत्वोपदेशे, अनुपृष्ठे, असूयायाम् अर्थात् निन्दायामपि अस्य प्रयोगः वर्तते। पश्यामः, इदं हि करिष्यति, कथं हि
इदं हि करिष्यति अत्र हेत्वपदेशे एषः एव एतत् कार्यं करिष्यति इदं हि करिष्यति कथं करिष्यति इति अनुपृष्ठे वेदे आगच्छति पुनः असूयायां निन्दायां कथं हि व्याकरिष्यति एषः तु एतत् कार्यं न कृतवान् कदापि कथं करिष्यति इति अत्र असूयायाः असूयार्थे अपि अत्र प्रयोगः दृश्यते किल किल इति विद्याप्रकर्षे यथा उदाहरणम् एवं किल अत्र एकम् इतोपि ध्यानं दातव्यं भवति यत् ननु इत्यस्य प्रयोगेन सह न अथवा ननु इत्यस्य प्रयोगकाले किल इत्यस्य अर्थः भिन्नः भवति वेदे यथा अथापि ननु इत्येताभ्यां प्रयुज्यते अनुपृष्ठार्थे न किलैवं ननु किलैवं अत्र अनुपृष्ठार्थे किल इत्यस्य प्रयोगः वर्तते अत्र किल इत्यस्य प्रयोगः अर्थद्वये भवति यथा विद्याप्रकर्षे तथा अनुपृष्ठे इति मा अत्र वेदे लोके च सर्वत्र निषेधार्थे भवति यथा माकार शीर माहार्षि इति वेदे प्रयोगः निषेधार्थे भवति खलु खलु इति च प्रतिषेधार्थे खलु कृत्वा खलु कृतम् इति प्रतिषेधार्थे प्रयोगः वेदे सर्वत्र खलु इत्यस्य प्रयोगः प्रतिषेधार्थे वेदे भवति इदानीं शश्वत शब्दः शश्वत निपातः शश्वत निपातः विचिकित्सार्थी अर्थे प्रयोगः शश्वत इत्यस्य निपातस्य प्रयोगः विचिकित्सार्थी अर्थे प्रयोगः वर्तते यथा शश्वत इति विचिकित्सार्थियो भाषायां लोके भाषायां शश्वत निपातः विचिकित्सार्थी अर्थे भवति शश्वत एवं इति अनुपृष्ठे एवं शश्वत एवं अनन्तरं भवति चेत् अनुपृष्ठार्थे प्रयोगः एवं शश्वत इति अस्वयं पृष्ठे इति अर्थपरिवर्तनं भवति शश्वत एवं प्रयोगः अस्माभिः क्रियते चेत् अत्र अनुपृष्ठार्थे अत्र प्रयोगः परन्तु एवं शश्वत अत्र अस्वयं पृष्ठे अस्य प्रयोगः इति यास्कः नूनम् आगच्छति अस्य विषये निरुक्ते बहव्यः चर्चाः कृताः वर्तन्ते इदानीं साधारणेन पश्यामः नूनम् इति नूनमस्ति न विचिकित्सार्थियो भाषायां नूनं यदस्ति तद् विचिकित्सार्थियो भाषायां लोके विचिकित्सार्थी अर्थे प्रयोगः वर्तते परन्तु उभयम् अन्वाध्यायम् अर्थात् छन्दसि वेदे चर्चयामः यथा एकस्मिन् मन्त्रे आगच्छति अगस्त इन्द्राय हविर्निरूप्य मरुद्भ्यः संचकार स इन्द्र एव परिदेवयाञ्चक्रे एकस्मिन् समये किं जातम् अगस्त्य ऋषि इन्द्राय हविर्निरूप्य हविर्निर्माणं कृतवान् परन्तु मरुद्भ्यः दत्तवान् तदा इन्द्रः कथयति वदति नानूनमस्ति ऋग्वेदस्य अयं मन्त्रः द्वितीयमण्डलस्य कथयति नानूनमस्ति नो अद्य न स्वः नस्तद्वेद यद्भुतम् अन्यस्य चित्तम् अभिसञ्चरेण्याम् उदाधीतं विनश्यति अद्य मया न प्राप्तं स्वः प्राप्स्यामि न वा न जाने नूनम् अत्र विभागकृतः पृथक् भावार्थे अत्र नूनम् इत्यस्य प्रयोगः यास्केन कृतः इदानीम् अग्रे गच्छामः पदपूर्त्यर्थे नूनम् इत्यस्य प्रयोगः कथं भवति
नूनं साते प्रतिवरं चरित्रे दुहीददिन्द्र दक्षिणामघोनि शिक्षा स्तोत्रेभ्यो मातिथक भगो नो बृहद्वदेम विदतेषु वीराः इति ऋग्वेदे अयम मन्त्रः। अत्र नूनं साते प्रतिवरं चरित्रे अत्र नूनम् इत्यस्य प्रयोगः अस्मिन् मन्त्रे पदपूर्ति अर्थे नूनम् इत्यस्य अर्थस्य शब्दस्य अत्र अर्थः नास्ति किमपि, केवलं पदपूर्ति अर्थे एव अस्य प्रयोगः वर्तते। केनापि उक्तमस्ति अपि मासम् असम्पूर्य, प्रायः महाभाष्ये एव इदं वाक्यमस्ति अपि मासम् असम्पूर्यात् छन्दोभङ्गं न कारयेत्। अस्य अत्र पदपूर्ति अर्थे एव पदपूर्ति यत् कुत्रापि भवति अस्यैव कल्पना दृश्यते। यथा यत्र कुत्रापि पदपूर्ति अर्थे शब्द निपातः आगच्छति तत् सर्वत्र केवलम् अनर्थकः भवति। पदपूर्ति इत्युक्ते अनर्थकः, तस्य अर्थः किमपि न भवति। अतः नूनम् अत्र पदपूर्ति अर्थे छन्दभङ्गः न भवेत्। ऋग्वेदस्य छन्दोबद्ध मन्त्राः भवन्ति, अतः छन्दभङ्गः न भवेत्, अतः अत्र दत्तमस्ति। इदानीं पश्यामः पदपूर्णार्थकनिपाताः केचन सन्ति। अस्य विषये किञ्चित् वदामि, पश्यतु। त्वनिपातः पदपूर्त्यर्थकनिपातः त्व, विनिग्रहार्थीय त्वनिपातः भवति। इदानीं पश्यतु कथं भवति इति। विनिग्रहार्थी अर्थात् पृथक्करण अर्थे अत्र निपातस्य प्रयोगः। ऋग्वेदस्य प्रसिद्धः मन्त्रः यथा ऋचान्त्वः पोषमास्ते पुष्वान् गायत्रन्तो गायति शक्वरीषु ब्रह्मा त्वो वदति जातविद्यां यज्ञस्य मात्रां मिमिमीत उत्वः एकः ऋत्विक् कर्मणां विनियोगमाचष्टे। ऋचाम् एकः पोषमास्ते पुष्वान्, अत्र पृथक्करणं भवति। चतुर्णां अत्र यः ऋत्विक् भवति तस्य कृते अत्र कर्म निर्दिष्टमस्ति अस्मिन् मन्त्रे। कः किं करोति इत्युक्ते होता नामक ऋत्विक् यः भवति सः ऋचा पोषमास्ति पुष्पान् होता अर्चनी इत्युक्ते देवानाम् आवाहनं करोति। पुनः यः शक्वरी उद्गाता नाम्नः ऋत्विक् भवति सः किं करोति, गायत्री शक्वरी मन्त्रस्य उच्चारणं करोति। पुनः यः ब्रह्मा भवति सर्वविद्यः सर्वं वेदितुमर्हति। ब्रह्मा जाते जाते विद्यां वदति, ब्रह्मा सर्वविद्यः सर्वं जानाति, निरीक्षणं करोति, निरीक्षणकार्यं करोति। अध्वर्यो भवति, अध्वर्यो सः यज्ञस्य नेता भवति। अध्वरं युनक्ति, पुनः अध्वर शब्दस्य व्युत्पत्ति निर्वचनं निरुक्तेन कृतं, निरुक्तारः यास्कः कृतः वर्तते, तद्विषये मया न गम्यते। इदानीम् अग्रे पश्यामः चेत् त्वविषये कं प्रथम कम इम इत उ त्वत्वत् इति पदपूर्त्यर्थकनिपाताः सन्ति। तेषु कम इत्यस्य प्रयोगः अत्र पदपूर्त्यर्थे कथं भवति वेदेषु उदाहरणेन पश्यामः। निष्वत्रासश्चिदन्निरो भूरितोकावृकादिव बिभ्यच्छन्तो वाशिरे शिशिरं जीवनाय कम्। अत्र कम इत्यस्य अर्थः किमपि नास्ति, केवलं पदपूर्त्यर्थे एव अत्र ऋग्वेदे प्रयोगः। ऋग्वेदस्य सर्वेषु मन्त्रेषु कम इत्यस्य प्रयोगः पदपूर्त्यर्थे एव वर्तते, अन्यत् किमपि नास्ति। पुनः इम एमेनं सृजतासुते आश्रितैनं सुते एमेनं सृजतासुते, अत्रापि इम इत्यस्य प्रयोगः पदपूर्त्यर्थकः एव। तमित् इत् इत्यस्य प्रयोगः पदपूर्त्यर्थे कथं भवति, कुत्रापि यत्र कुत्रापि वेदे इत् आगच्छेत् चेत्
तत् पदपूर्त्यर्थे एव प्रयोगः यथा अथवा अनर्थकः यथा तमिद वर्धन्तु नो गिरः मंत्रः एवमपि भवितुं शक्नोति तं वर्धन्तु नो गिरः परन्तु तम इत वर्धन्तु नो गिरः इत इत्यत्र प्रयोगः इत इत्यस्य प्रयोगः केवलं पदपूर्त्यर्थे एव वर्तते। इदानीम् अयमुते समतसि उकारस्य प्रयोगः अपि अस्माभिः दृष्टम्। उकारस्य प्रयोगः यत्र कुत्रापि पृथक्करणे अर्थे अपि भवति परन्तु अत्र यत्र कुत्रापि उकारः पदपूर्त्यार्थे अपि भवति यथा अयमुते समतसि अयं शब्दः परन्तु अयमु इति प्रयोगः अयं ते समतसि भवितुं शक्नोति परन्तु अयमु इति अनर्थकः। इव इति इव यत्र कुत्रापि उपमार्थे इव इत्यस्य प्रयोगः वर्तते परन्तु यत्र कुत्रापि ऋग्वेदे इव इत्यस्य प्रयोगः अपि अनर्थकरूपेण कृतः वर्तते। इदानीं एकम् उदाहरणम् अत्र मया दीयते मया उच्यते। इदानीं हविर्भिरेके स्वरतः सचन्ते सुन्वन्त एके सवनेषु सोमान् सचीर्मदन्त उत दक्षिणाभिर्न इत् जिह्वायन्तो नरकं पताम। अत्र नरकं पताम न इत् निपातद्वयस्य प्रयोगः एकस्मिन्नेव स्थले भवति न तथा इत्। अत्र न पदपूर्त्यर्थे एव नकारः तथा इत् उभावपि निपातौ अत्र एकस्मिन्नेव स्थले प्रयोगः भवति चेत् पदपूर्त्यर्थे एव भवति इति। एवं प्रकारेण यथा अस्माकं यास्काचार्यः निर्दिष्टो वर्तते तद्वत् अत्र मया प्रस्तुतं। यत्र कुत्रापि समस्या अस्ति अथवा प्रश्नाः सन्ति चेत् प्रष्टुं शक्नुवन्ति। धन्यवादाः। धन्यवादाः आचार्य। तत्र अस्माकम् आह्वानम् अङ्गीकृत्य स्वयं विषयः उपस्थापितं भवति तदर्थं धन्यवादाः। एवमेव एतादृश उपक्रमाणां निर्वहणे प्रोत्साहनं दीयते अस्माकं कुलगुरुभिः एवं सञ्चालकैश्च। तेभ्यः अपि धन्यवादाः अस्मिन् सन्दर्भे दीयन्ते। शान्तिमन्त्रेण अस्य कार्यक्रमस्य समापनं करिष्यामः। ॐ नमः पूर्णमिदं पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्ति शान्तिः। भवतां कृते अपि धन्यवादाः। भवद्भिः अहम् अवसरः दत्तः अतः धन्यवादाः। कुलपतिभिः तु अस्ति एव भवतः अत्र मार्गदर्शनं मुहुर्मुहुः भवति एव अतः धन्यवादाः। धन्यवादाः।